तन्त्रज्ञः त्रिवर्गफलदायकः। तन्त्रज्ञो मन्त्रदाता च धाममात्रप्रदायकः। जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः। दुर्गपालः क्षेत्रनाथो रतिशो रतिनायकः। बलि विश्वबलाचारी बलदो बलिवामनः। दरहासः शरच्चन्द्रः परमः परपालकः। अकारादिमकारान्तो मध्यकारस्वरूपधृक्। स्तुतिस्थायी सोमपाश्च स्वाहाकारस्वधाकरः। उदारः परमाधार उद्धता परमेश्वरः। कल्पवृक्षः कृपाध्यक्षो यक्षरक्षः कृपामयः। विदग्धश्चतुराध्यक्षस्त्रैलोक्यलोकतारकः। कञ्जाक्षः पुण्डरीकाक्षो सुकटाक्षो मनोहरः। पङ्कजाक्षो विशालाक्षो सुकटाक्षो गुणोत्तमः। विश्वोदरो विश्वम्भरो।